वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यो नमः। शुद्धिकौमुदी वर्गे एतदस्ति षट्चत्वारिंशत्तमं सत्रम्। पुस्तके 1सप्तत्यधिकशततमं पृष्ठं वयं परिशीलयन्तः आस्म। पूर्वं कष्टात् भीताः वयं न रोदिमः इति वाक्यस्य चिन्तनं कृतमस्ति। रोदिमः इति न वक्तव्यं, रुदिमः इति वक्तव्यम् इति निर्णयः कृतः अस्ति। ततः अग्रिमं वाक्यम् इदानीं परिशील्यते। कार्यक्रमः 5 आरभते। अन्यत् उदाहरणं वक्तव्यं चेत् शुद्धिकौमुदी वर्गः 11 आरभते। शुद्धिकौमुदी वर्गः 11 आरभते। तत्सदृशमेव वाक्यमस्ति। कार्यक्रमः 5 आरभते, किन्तु आरभते इति न वक्तव्यम्, आरभ्यते इति वक्तव्यम्। आरभते न आरभ्यते इति वक्तव्यम्। किमर्थम् इति चेत् राभस्यार्थकः रभधातुः, रभराभस्ये इति धातुः। सः धातुः अस्ति सकर्मकः, कर्मणः अपेक्षां करोति, सकर्मकः धातुः अस्ति। राभस्यं नाम किम्? राभस्यं नाम उपक्रमः। अतः तदनुगुणतया एव कर्तृकर्मादिपदयोजनं चिन्तनीयम्। आरभते इत्यस्य कार्यक्रमः एव कर्म। कार्यक्रमः आरभते इति न वक्तव्यं, कार्यक्रमं भवति किल, अतः कार्यक्रमम् इति वक्तव्यं भवति। कार्यक्रमः एव कर्म भवति, अतः कार्यक्रमम् आरभते इति प्रयोक्तव्यम्। तदा तु कः कर्ता कः इति प्रश्नः भवति। तदा व्यवस्थापकगणः इत्यादयः कर्तृपदत्वम् आप्तुम् अर्हन्ति। व्यवस्थापकगणः 5 कार्यक्रमम् आरभते एवं वक्तव्यं भवति। यदि कार्यक्रमस्य प्रथमा एव इष्यते, न अहं कार्यक्रमः इत्येव वक्तुम् इच्छामि इति यदि इष्यते, तर्हि आरभ्यते इति कर्मणि रूपं प्रयोक्तव्यम्। कार्यक्रमः प्रथमाविभक्तिः अङ्गीक्रियते, किन्तु प्रारभतेन कार्यक्रमः प्रारभ्यते। 11 शुद्धिकौमुदी वर्गः आरभ्यते इति वक्तव्यं। तदा तु जनैः इति कर्तृपदं भवितुम् अर्हति। कार्यक्रमः इति कर्म अस्ति चेत् जनैः इति कर्तृपदं वक्तव्यं भवति। शुद्धिकौमुदी वर्गः 11 आरभ्यते इति उच्यते चेत् कर्ता वक्तव्यः, विश्वासेन अथवा शिक्षकेण इति वक्तव्यं भवति। जनैः इत्यादि कर्तृपदं भवितुम् अर्हति। कार्यक्रमः आरब्धः इति प्रयोगः क्रियते। कार्यक्रमः आरब्धः इत्यादौ कार्यक्रमस्य कर्तृत्वं, क्रियायाः च अकर्मकत्वं स्यात् इति भ्रान्तिः भवितुम् अर्हति केषाञ्चित्। एषा भ्रान्तिः एव, किन्तु तत्रापि सकर्मकत्वं तु अस्ति एव।
अतः कार्यक्रमस्य कर्मत्वमेव तत्रापि। अतः कार्यक्रमः आरब्धः इति वाक्यं भवतु नाम, पञ्चवादने कार्यक्रमः आरब्धः इति वाक्यमस्ति। कर्तृपदं यद्यपि न उक्तं, कार्यकर्तृभिः पञ्चवादने कार्यक्रमः आरब्धः, एवं कार्यकर्तृभिः इत्यादिकम् अध्याहर्तव्यं भवति। तत्रापि कार्यक्रमस्य कर्मत्वमेव कर्मणि प्रयोगः इति वक्तव्यं भवति। अग्रिमं पृष्ठम्। युद्धं भविष्यति इति विश्वसनीया वार्ता। देशस्य स्थितिः गम्भीरा अस्ति। सीमा प्रदेशे सेनायाः नियोजनं जायमानमस्ति। किमर्थम् इति चेत् युद्धं भविष्यति इति विश्वसनीया वार्ता अस्ति। एवं प्रयोक्तुं शक्यते वा न वा इति प्रश्नः। विश्वसनीया वार्ता इति प्रयोगे न कोऽपि दोषः, अतः प्रयोक्तुं शक्यते एव। विश्वसनीया इत्यत्र तव्यप्रत्ययः, तव्यत् प्रत्ययः, विश्वसनीय तव्यत् अनियर् प्रत्ययः वस्तुतः। विश्वसनीय इत्यत्र तव्यत् प्रत्ययः न अनियर् प्रत्ययः, दोषः अस्ति अत्र। स च विधिमात्रे एव अस्ति इति न। तव्यत् अनियर् प्रत्ययौ स्तः। सामान्यतः विध्यर्थे प्रयोगः क्रियते, किन्तु सः कृत्यप्रत्ययगणे अपि अन्तर्भवति। पूर्वं मया उक्तमासीत्, कृत्प्रत्ययाः ये सन्ति तेषु एव चिताः केचन कृत्यप्रत्ययाः इति कथ्यन्ते। कृत्यप्रत्ययाः अर्हादि अर्थेषु अपि विहिताः। अर्हादि अर्थेषु अपि एते कृत्यप्रत्ययाः विहिताः सन्ति। अर्हे कृत्यतृचश्च सूत्रम्। तस्मात् तव्यदन्तस्य विद्याध्यर्थकत्वं यथा तथैव अर्हार्थकत्वम् अपि अस्ति एव। अर्हार्थकम् इति अस्ति एव। अतः विश्वासार्हा इत्यर्थे, विश्वासयोग्या इत्यर्थे विश्वसनीया इति प्रयोगः साधुः एव। एतद् वाक्यमस्ति, युद्धं भविष्यति इति विश्वसनीया वार्ता अस्ति। कः अर्थः? विश्वसितुं योग्यं, निश्चयेन विश्वासार्हा अस्ति एषा वार्ता। तस्मिन् अर्थे अस्ति सः प्रयोगः, सः युज्यते एव। एतादृशाः अन्ये केचन अर्हशक्याद्यर्थे विद्यमानाः प्रयोगाः यथा, पूर्वमपि यद्यपि एतादृशाः बहवः प्रयोगाः दर्शिताः एव, पुनः अपि दर्शयति ग्रन्थकारः। गणनीया समस्या, काचित् समस्या उत्पन्ना अस्ति, एषा निश्चयेन गणनीया, इत्युक्ते गणयितुं योग्या, उपेक्षितुम् अयोग्या गणनीया समस्या अस्ति। तथैव रमणीयं रूपम्, अत्यन्तं सुन्दरम् इत्यर्थे रमणीयं रूपम् अनियर् प्रत्ययः अस्ति, किन्तु अर्ह इत्यर्थे, योग्य इत्यर्थे अस्ति। अतः रमणीयं रूपम्। सो एतादृशाः अपि प्रयोगाः भवितुम् अर्हन्ति। अतः विश्वसनीया वार्ता इति प्रयोगः न दोषाय। अग्रिमं वाक्यमस्ति, आतपकारणात् हिमं द्रवितं भवति। बहूनां मुखात् श्रूयते एवं वाक्यप्रयोगः। पयोहिमं हस्तेन गृह्णीमः। पयोहिमं यदि हस्तेन गृह्णाति शीघ्रमेव द्रवितं भवति इति वदामः। द्रुतं भवति इति प्रयोक्तव्यं, न तु द्रवितं भवति इति। गत्यर्थकस्य द्रु धातोः, द्रु गतौ इति धातुः, तस्य धातोः क्तप्रत्यये सति द्रुतम् इति रूपं भवति, न इडागमः।
इट् भवति चेत् पुनः द्रवितम् इति भवितुमर्हति, किन्तु इडागमः नास्ति। शीङ् पूङ्भ्याम् अन्यस्य धातोः परस्य निष्ठाप्रत्ययस्य इट् न इति। निट् नाम निष्ठाप्रत्ययः नाम क्तक्तवतु निष्ठा, क्तप्रत्ययस्य क्तवतु प्रत्ययस्य च निष्ठा इति संज्ञा अस्ति। निष्ठाप्रत्ययस्य इट् न भवति। एतद्विषये विस्तरं यदि द्रष्टुम् इच्छन्ति, यदि ज्ञातुम् इच्छन्ति, विस्तरार्थम् इड् व्यवस्था इति पुस्तकं द्रष्टव्यम्। अनेन ग्रन्थकारेण एव लिखितम् इड् व्यवस्था इत्येकं लघुपुस्तकमस्ति, संस्कृतभारत्या एव प्रकाशितमस्ति। यदि विस्तरं द्रष्टुम् इच्छन्ति तत् पुस्तकं परिशील्यताम्। विस्तरार्थम् इड् व्यवस्था कृत्सु इति पुस्तकं द्रष्टव्यम्। अतः प्रकृतं तु किमिति चेत् द्रुतम् इति रूपम्। द्रवशब्दस्मरणात् केचन द्रवितम् इति प्रयोगं कुर्युः। वयं द्रवशब्दं सम्यक् जानीमः। जलम् इति किञ्चन द्रवम् अस्ति, तैलमपि द्रवम् अस्ति, द्रवशब्दं सम्यक् जानीमः। तस्मात् कारणात् एव द्रवितम् इति कदाचित् प्रयुञ्ज्महे। तत्तु भ्रान्त्या। अग्रिमं वाक्यमस्ति, अतीयमानस्य वर्षस्य कार्यक्रमाः अधो निर्दिष्टाः सन्ति। वर्षम् अतीतं न अतीतम् इतोपि कानिचित् दिनानि सन्ति। अतीते वर्षे किं किं कार्यं कृतम् इति अस्माभिः गणना करणीया अस्ति। सद्यः एव अतीयते वर्षं, तदा अतीयमानस्य वर्षस्य कार्यक्रमाः अधो निर्दिष्टाः सन्ति इति उपरि सूचना अस्ति। अतीयमानस्य इति न वक्तव्यम्। अतीयतः वर्षस्य इति वा अतीयातः वर्षस्य इति वा प्रयोगः अत्र भवितुम् अर्हति। अतीयतः वर्षस्य अथवा अतीयातस्य, अतीयातः वर्षस्य अतीयातः वर्षस्य इति प्रयोगः करणीयः भवति। अतीयमानस्य वर्षस्य इत्येषा आनुपूर्वी अत्र न युज्यते। कथं, किमर्थम् इति चेत् अतीयमानपदस्य स्वरूपम् आदौ अवगन्तव्यम्। अतीयमानम् इति पदं कथं सिद्धम् अभवत् एतद् ज्ञातव्यम्। अतिपूर्वकात् गत्यर्थकात् इण् धातोः, इण् गतौ इति धातोः कर्मणि यक् प्रत्यये कृते यकि अतीयते इति रूपम्। इण् गतौ धातुः कर्मणि यक् प्रत्ययः अतीयते इति रूपं भवति। कर्तरि तु अत्येति इति रूपम्। एतद् वस्तुतः कर्मणि अतीयते इति कर्मणि, कर्तरि अत्येति इति वक्तव्यम्। कर्तरि तु अत्येति इति वक्तव्यं कर्तरि। तस्मात् शानचि अतीयते इति कर्मणि यद् रूपमस्ति तस्मात् शानच् प्रत्यये कृते सति अतीयमानम् इत्यस्य रूपस्य सिद्धिः भविष्यति। कर्मणि शानचः विधानात् सिद्धं यत् अतीयमानपदं कर्मणः विशेषणम् इति। कर्मणः विशेषणम् अतीयमानं वर्षम्। उपर्युक्तस्य वाक्यस्य प्रयोक्ता तु वर्षस्य कर्तृत्वम् इच्छति। अतीयमानस्य वर्षस्य, वर्षं स्वयम् अत्येति तस्य वर्षस्य इति वक्तव्यं, किन्तु सः वदन्नस्ति अतीयमानस्य वर्षस्य इति वदन्नस्ति। उपर्युक्तस्य वाक्यस्य प्रयोक्ता तु वर्षस्य कर्तृत्वम् इच्छति।
वर्षम् अतीतं कालः अत्येति इत्यादयः प्रयोगाः तस्य इष्टाः। अतीयमानपदं कर्तुः विशेषणं भवितुं नार्हति, कर्मणः विशेषणं भवितुम् अर्हति। अतः अतीयमानं वर्षम् इति प्रयोगः चिन्त्यः एव। वर्षस्य कर्तृत्वविवक्षायाम् अत्येति, अतियाति इत्यादीनां धातूनां शत्रन्तं रूपं विशेषणत्वेन प्रयोक्तव्यम्। अति उपसर्गः इण्गतौ धातुः चेत् एति अत्येति इति रूपं भवति। एवमेव अति उपसर्गः या प्रापणे धातुः चेत् अति याति इति रूपं भवति। अतः एकं तु अत्येति, अन्यदेकम् अति याति इति रूपं भवितुमर्हति। तस्यैव शत्रन्तं रूपम्, अत्येति इत्यस्य शत्रन्तं रूपं यदस्ति अतियन् इत्यस्ति। अनन्तरम् अतियाति इत्यस्य शत्रन्तं रूपम् अतियान् इति भवति। तदेव षष्ठी अत्र दर्शिता अस्ति। अतियतः वर्षस्य अथवा अतियातः वर्षस्य, उभयत्रापि शत्रन्तस्य प्रयोगः कृतः अस्ति। अतियतः वर्षस्य अतियातः वर्षस्य इति भवितुम् अर्हति। अतः वर्षस्य कर्तृत्वविवक्षायाम् अत्येति, अतियाति इत्यादीनां धातूनां शत्रन्तं रूपं विशेषणत्वेन प्रयोक्तव्यम्। तदा तु अपेक्षितस्य अर्थस्य सिद्धिः भवति। यथा इदानीम् उक्तं तथा। एतदत्र अवधेयम्। केचन कालजयिनः भवन्ति, इत्युक्ते कालं विरुध्य जयं प्राप्तवन्तः भवन्ति, ते कालजयिनः। केचन कालजयिनः भवन्ति, ते तु वर्षमपि अतियन्ति। कालजयी वर्षम् अत्येति, कालजयी कश्चन कर्ता, सः वर्षम् अत्येति। वर्षम् इति तत्र कर्मपदम्। कालजयी वर्षम् अत्येति इति यदि वाक्यप्रयोगः इष्टः स्यात् तर्हि कालजयिना अतीयमानं वर्षम् इत्येषा आनुपूर्वी अपि सिद्धा स्यात्। अतीयमानं वर्षम् इत्येव साधु इत्येव साधनीयम् इत्यस्ति चेत् तत्पूर्वं कर्तृपदं किञ्चित् निवेष्टव्यम्। कीदृशं कर्तृपदं भवितुमर्हति इति चेत् कालजयी। कालजयिना अतीयमानं वर्षम् इति भवितुमर्हति। एतादृशे शिष्टप्रयोगे सति एव साधुत्वकथनाय अयं पन्थाः आश्रयणीयः। साधुत्वकथनं शक्यं, तथापि शिष्टप्रयोगः अस्ति वा इति परिशीलनं करणीयम्। अन्यथा तु अतीयमानं वर्षम् इत्यस्याः आनुपूर्व्याः परित्यागः एव वरम्। अतः सरलतया वयं गतस्य वर्षस्य, अतीतस्य वर्षस्य इत्येव वदामश्चेत् वरं, पुनः अतियतः वर्षस्य, अतियातः वर्षस्य इति कथनेन बोधेपि कदाचित् कश्चन क्लेशः भवति। अस्तु नाम, यदि कदाचित् कालः अत्येति इत्यादौ अकर्मकत्वं इष्येत तर्हि अतीयमानम् इति शानजन्तं रूपं साधु स्यादपि। अकर्मकात् शानच् भवति, भावे शानच् भवति। तदापि वर्षपदस्य विशेषणत्वं तु दुष्यति एव। अतीयमानपदं सिद्धं भवेत्, किन्तु तद् वर्षपदस्य विशेषणं तु भवितुं नार्हति। अतः यथा कथमपि चिन्तितं चेदपि एतस्य परिहारः एव वरम् इति भासते। अग्रिमं वाक्यम्। उड्डीयमानः पक्षी व्याधेन मारितः।
व्याधः मृगयां कर्तुं गतवान् आसीत्, कञ्चित् पक्षिणं दृष्टवान्, पक्षी उड्डीयमानः आसीत् एतस्य प्रयोगानुसारेण। अतः उड्डीयमानः पक्षी व्याधेन मारितः। उड्डीयमानः इति न वक्तव्यं, दोषः। उड्डयमानः इति प्रयोगः वरम्। पक्षी डयमानः आसीत्, उत् इति उपसर्ग, उड्डयमानः आसीत्, उड्डयमानः पक्षी व्याधेन मारितः। आकाशगत्यर्थकस्य डीङ् धातोः, डीङ् इति धातु, डीङ् विहाय सा गतौ इति धातु, तस्य धातोः प्रथमगणे अस्ति सः, प्रथमगणीयस्य तस्य धातोः कर्तरिरूपं डयते इति। डयते डयते महद्विमानम् इति बालाः गायन्ति खलु, डयते। प्रायः अयमेव धातुः आधिक्येन प्रयुज्यते लोके। स च धातुः सकर्मकः, तस्य कर्मणि रूपं दीयते। डयते इति कर्तरे कर्तरि, दीयते इति कर्मणि। दीयमानः इति रूपं कर्मणि शानजन्तम्, इदानीं यदुक्तमस्ति दीयमानः पक्षी इति, कर्मणि शानजन्तं रूपं, तत्तु कर्तृभूतस्य पक्षिणः विशेषणं भवितुं नार्हति। डयते इति कर्तरि, तस्मात् शानचि डयमानम् इति रूपं, तच्च पक्षिणः कर्तृभूतस्य विशेषणं भवितुम् अर्हति। अतः डयमानः पक्षी इति प्रयोगः साधुः। अतः डयमानं पक्षिणं व्याधः मारितवान् इति वक्तुं शक्नुमः। तो डयमानः पक्षी व्याधेन मारितः इति वक्तुं शक्यते। पुनः किञ्चित् विचारः क्रियते। डीङ् विहाय सा गतौ धातुः चतुर्थगणीयः अपि कश्चन अस्ति, तस्य कर्तरिरूपं दीयते इत्येव। अतः पक्षी आकाशे दीयते इत्यपि भवितुम् अर्हति। अन्यः धातुः, प्रथमगणे विद्यमानः धातुः न, चतुर्थगणे विद्यमानः धातुः। अतः पक्षी आकाशे डीयते इति अहं वदामि इति कश्चन वदेत्। तस्य कर्तरिरूपं दीयते इति। चतुर्थगणीयात् कर्तरि शानचि दीयमानं रूपम् इति सिद्धं भवति। शानच् प्रत्ययः आत्मनेपदिनां कर्तरि अपि भवति। यथा कम्पमानः गोविन्दः, कम्पमाना लता, कर्तरि शानच् अस्ति। एवमेव डीयते, डीयमानः पक्षी इति कर्तरि एव शानच् इति अहं वदामि। डीयमानः पक्षी इत्यत्र चतुर्थगणीयः डीङ् धातुः प्रयुक्तः, न तु प्रथमगणीयः इति यदि भवन्तः वदेयुः तर्हि न तत्र विवादं कर्तुम् इच्छामः वयम्। किं वदामः इति चेत्, सामान्यतया अधिकतया प्रथमगणस्य धातोः प्रयोगः क्रियते। डयते इति लट्लकारे रूपं, तस्यैव प्रयोगः अधिकतया क्रियते। तो डयते इत्यस्य शानजन्तं रूपं तु कर्मणि एव, डयते डयमानः पक्षी इत्यादिकम्। अनन्तरं न दीयते इत्येव कर्तरि चतुर्थगणीयः धातुः प्रयुज्यते, तस्य शानजन्तं रूपं दीयमानम् इति वयं वदामः इति बहु अनुरोधं कुर्वन्ति चेत् वयं तत्र विवादं कर्तुं न इच्छामः। भवितुम् अर्हति इति ग्रन्थकारः वदति। अग्रिमं वाक्यमस्ति। वाक्यमेतत् अनूदितव्यं भवता। शिक्षकः पाठयन्नस्ति, छात्राय एकं वाक्यं ददाति, एतद्वाक्यं भवता अनूदितव्यम्, अनुवादः करणीयः इत्यर्थे सः वदन् अस्ति।
अनूदितव्यम् इति अपशब्दः, अनुवदितव्यम् इति अनुवक्तव्यम् इति वा प्रयोक्तव्यम्, अनूदितव्यम् इति न वक्तव्यम्। किमर्थम् इति चेत् वद व्यक्तायां वाचि इति धातोः तव्यति प्रत्यये कृते वदितव्यम् इति रूपं भवति। तर्हि अनूदितम् इति प्रसिद्धमस्ति खलु, अनूदितं तप्रत्यये सति तत् प्रसिद्धमेव, आं सत्यं, किन्तु तव्यत् प्रत्यये सति अनुवदितव्यम् इति रूपं भवति। किमर्थम् इति चेत् सम्प्रसारणे सति एव उदितव्यम् इति रूपं स्यात्। वकारस्य उकारादेशः भवति चेदेव उदितव्यम् इति रूपं भवितुम् अर्हति, किन्तु सम्प्रसारणं किति प्रत्यये परे एव। अनूदितम् इति यदुक्तवान्, अनु उदितं, तत्र तु कत प्रत्ययः, कत प्रत्यये आरम्भे तु ककारः अस्ति। एवमेव अनूदितवान् कृतवत् प्रत्ययः, तत्रापि ककारः आरम्भे अस्ति, अतः किति कित् प्रत्ययः सः अस्ति। कित् प्रत्यये परे एव सम्प्रसारणं भवति। वचि स्वपि यजादीनां किति इति सूत्रम्। तव्यत् प्रत्ययः न कित् तव्यत्, तत्र ककारः नास्ति, अतः सम्प्रसारणम् अपि न। तव्यत् प्रत्ययः कित् नास्ति, तदर्थं सम्प्रसारणं नास्ति। यदि तस्मात् कारणात् किम् अभवत्, अनुवदितव्यम्, अनुवदितव्यम् इत्येव रूपं सिद्धम् अभवत्। अनन्तरम् अन्यः धातुः अस्ति, वच परिभाषणे इति धातुः अस्ति। यदि परिभाषणार्थकः वच धातुः इष्येत, तर्हि ततः तव्यति वक्तव्यम् इति रूपं, वक्तव्यम्। अत्रापि तव्यतः कित्व अभावात् न सम्प्रसारणम्। अत्र अस्माकं संशयः न भवति वच धातोः प्रयोगे, किन्तु वद धातोः प्रयोगे एव तव्यति प्रत्यये कृते सति अनूदितव्यम् इति कदाचित् मनसि भावना भवति, अनूदितम्, अनूदितवान् इत्यादि प्रयोगान् स्मृत्वा, किन्तु तव्यत् प्रत्यये कृते सति अनुवदितव्यम् इत्येव वक्तव्यम्। अनुवदितव्यम्, अनुवदनीयम्। वच धातुः चेत् अनुवक्तव्यम्, अनियर् चेत् अनुवचनीयम् इत्यपि भवति। अग्रिमं वाक्यं, तदनुसृतं मया एवं कृतम्। कञ्चित् कार्यकर्तारं ज्येष्ठः पृच्छन् अस्ति, भवता किमर्थम् एवं कृतम् इति। सः वदति, सः उक्तवान्, सः मार्गदर्शनं कृतवान्, तदनुसृतं मया कार्यं कृतं। बहूनां मुखात् एतद् वाक्यमपि श्रूयते, तदनुसृतं मया एवं कृतं। तदनुसृतम् इति न वक्तव्यम्, तदनुसारम् इति, तदनुसारेण इति वा प्रयोक्तव्यम्। तदनुसृतं न तदनुसारम् अथवा तदनुसारेण इति प्रयोक्तव्यम्। अनुसृतम् इत्यत्र अनुपूर्वकस्य सृधातोः कर्मणि क्तः, अनुसरणरूपः भावार्थः अत्र अपेक्ष्यते। तस्मिन्नर्थे क्तान्तस्य प्रयोगः न संगच्छते। अनुसार शब्दः भावार्थकः घञन्तः, अनुपसर्गपूर्वकः सृधातुः भावे घञ् प्रत्ययः, अनुसारः इति रूपं भवति। द्वितीयान्तेन क्रियायाम् अन्वये अनुसारम् इति रूपं भवितुम् अर्हति। तदनुसारं
मया एतद् कार्यं कृतम् इति भवितुमर्हति। उभयथापि साधुता एवमेव अनुसारेण तृतीयापि भवितुमर्हति। तदनुसारम् अथवा तदनुसारेण द्वयमपि प्रयोक्तुं शक्यं, न तु तदनुसृतम् इति। अग्रिमं वाक्यमस्ति, बहु प्रसिद्धं वाक्यं। जनैः व्यवह्रियमाणा भाषा कथं निर्जीवा स्यात्। प्रायः वयं सर्वेपि एतद् वाक्यं वदामः। संस्कृतं सर्वैः जनैः व्यवह्रियमाणा भाषा आसीत् इति वदामः। व्यवह्रियमाणा इत्यत्र शानच प्रत्ययः, अतः एवं न वक्तव्यं। कथं वक्तव्यं? यया व्यवह्रियते सा भाषा इति भङ्ग्यन्तरेण कथनमेव वरम्। किमर्थम् इति चेत् व्यवह्रियमाणा भाषा इत्यत्र व्यवह्रियमाणा इत्यत्र शानच प्रत्ययः। सः कर्तृर्थे कर्मार्थे वा भवितुमर्हति, शानच प्रत्ययः। व्यवहारक्रियायां भाषायाः भवति करणत्वम्, अतः एव संस्कृतेन सम्भाषणं कुरु इत्यादयः व्यवहाराः संगच्छन्ते। करणमस्ति, करणे तृतीया इति तृतीया विभक्तिः, संस्कृतेन सम्भाषणं करोमि इति वाक्यम्। करणार्थः शानच् प्रत्ययेन न अभिधीयते। करणम् इत्यर्थः शानच् प्रत्ययेन न अभिधीयते। अतः यया व्यवह्रियते सा भाषा इति आनुपूर्वी एव आश्रयणीया भवति। सो एषा आनुपूर्वी एव परित्यक्तव्या। जनैः व्यवह्रियमाणा भाषा इति आनुपूर्वी परित्यक्तव्या। जनैः यया भाषया व्यवह्रियते सा भाषा जीवति इति भङ्ग्यन्तरेण एव वक्तव्यं भवति। सः भाषां व्यवहरति इति यदि प्रयोगः साधुः स्यात्, संस्कृतभाषां व्यवहरति इति प्रयोगः यदि साधुः स्यात्, तर्हि व्यवह्रियमाणा भाषा इति प्रयोगः साधुः अभविष्यत्। भाषां व्यवहरति इत्यस्ति चेत् कर्मणि प्रयोगे व्यवह्रियमाणा भाषा इति प्रयोगः कथमपि उचितः अभविष्यत्। किन्तु व्यवहारार्थकस्य क्रियापदस्य भाषा न कर्म, करणमेव, भाषायाः करणत्वमेव, न तु कर्मत्वम्। अतः व्यवह्रियमाणा भाषा इति प्रयोगः दोषाय भवति। किञ्चित् कष्टं भवेत्, तथापि अभ्यासं कुर्मः। यया व्यवहारः क्रियते सा भाषा इत्येव वक्तव्यं, व्यवह्रियमाणा भाषा इति न वक्तव्यम् इति मनसि धारयामः। अग्रिमम्, न दृश्यतः भवन्तौ येषु दिनेषु। द्वौ आगच्छतः, बहु कालात् अनन्तरं तयोः दर्शनं जातमस्ति। अतः प्रश्नकर्ता वदन्नस्ति, न दृश्यतः भवन्तौ येषु दिनेषु। न दृश्यतः इति न वक्तव्यं, न दृश्येते इति प्रयोक्तव्यं। दृश्यते इति दृशिधातोः कर्मणि रूपं, लट् लकारे प्रथमपुरुषे एकवचनरूपं। तच्च आत्मनेपदी, तस्य प्रथमपुरुष द्विवचनान्तं रूपं दृश्येते इति भवति। सर्वदापि गच्छति गच्छतः, पठति पठतः, तद्वदेव दृश्यतः इति उक्तं स्यात् अस्माभिः, किन्तु दृश्यते दृश्येते इति वक्तव्यं। कर्मपदं द्विवचने अस्ति इत्यतः क्रियापदमपि द्विवचनान्तमेव स्यात्। अतः येषु दिनेषु भवन्तौ न दृश्येते एव इति वक्तव्यम्। अग्रिमं वाक्यं, भवता अहं स्मर्यते किम्। मां विस्मृतवान् एव पुरतः विद्यमानः इति मम मनसि संशयः अस्ति।
अतः पृच्छन्नस्मि भवता अहं स्मर्यते किम् इति वदन् स्मर्यते किम् इति न वक्तव्यम्। किमर्थं? कर्तृपदं किमस्ति? अहम् इत्यस्ति। अतः किं वक्तव्यं? स्मर्ये किम् इति प्रयोक्तव्यं। स्मर्ये कर्मणि प्रयोगीयं वाक्यम् एतत्। भवता अहं स्मर्यते किम् इति यद्वाक्यमस्ति कर्मणि प्रयोगीयं वाक्यम्। अत्र कर्मपदमस्ति अस्मच्छब्दः, अहम् इति कर्मपदमस्ति। स च एकवचनोपेतः। तस्मात् क्रियापदमपि उत्तमपुरुषीयम् एकवचनान्तं च भवेत्। तस्मात् स्मर्ये इति प्रयोक्तव्यम्। स्मर्यते, स्मर्येते, स्मर्यन्ते, स्मर्यसे, स्मर्येथे, स्मर्यध्वे, स्मर्ये, स्मर्यावहे, स्मर्यामहे। अतः स्मर्ये इति वक्तव्यम्। तस्मात् स्मर्ये इति प्रयोक्तव्यम्। एतदत्र स्मर्तव्यम्। कर्मणि प्रयोगे यदा कर्मपदं युष्मच्छब्दः अस्मच्छब्दः वा स्यात् तदा क्रियापदप्रयोगे विशेषावधानम् आवश्यकमेव। एतादृशानि वाक्यानि दैनन्दिनजीवने विरलतया एव प्रयुज्यन्ते। तादृशानां प्रयोगः यत्र क्रियते तत्र अधिकम् अवधानं तु आवश्यकमेव, अन्यथा दोषस्य संभावना अधिका अस्ति। कानिचन उदाहरणानि यथा भवता अहं ज्ञाये किम्, भवान् मां जानाति किम् इति वक्तव्यं। कर्मणि प्रयोगे वदामि। भवता अहं ज्ञाये किम्, ज्ञायते न, भवता अहं ज्ञाये किम्। भवता आवां तत्र तत्र दृश्यावहे एव ननु। किमर्थमिति चेत् आवाम् इति कर्मपदमस्ति। अतः भवता आवां तत्र तत्र दृश्यावहे ननु। अनन्तरं वयं कदा आहूयामहे भवता, कदा आहूयामहे भवता। प्रायः एतद्वाक्यं तु न वदेम एव कदापि। त्वं मया सर्वदा स्मर्यसे एव, त्वं मया स्मर्यसे। केनापि अहं स्मर्ये एषु दिनेषु, कोऽपि मम स्मरणं कुर्वन् अस्ति इति वक्तव्यं। कर्मणि प्रयोगं कर्तुम् इच्छामि। केनापि अहं स्मर्ये एषु दिनेषु इत्येवम्। अतः किञ्चित् जागरूकता वोढव्या अस्मिन् विषये। अग्रिमं वाक्यमस्ति पाचकः तण्डुलं पक्तवान्। यद्यपि पक्वशब्दविषये क्तप्रत्ययान्तरूपविषये पूर्वम् आगतमस्ति, तस्यैव पुनः स्मारणमिव क्रियते। पाचकः तण्डुलं पक्तवान्। पक्तवान् इति अपशब्दः, पक्ववान् इति प्रयोक्तव्यम्। पाचकः तण्डुलं पक्ववान्। पच धातोः निष्ठा प्रत्यये क्तक्तवतु निष्ठा शब्देन निर्दिश्येते स्मारितमस्ति। पचो वः इति सूत्रेण निष्ठा तकारस्य वकारविहितः। पूर्वम् एतत् सम्बन्धे काचित् कथा अपि उक्ता आसीत्। अस्तु नाम, अतः पक्ववान् इत्येव प्रयोगः साधु, न तु पक्तवान्। एवमेव पाचकेन तण्डुलः पक्वः इत्येव प्रयोक्तव्यं, न तु पक्तः इति। अग्रिमं वाक्यमस्ति भवताम् आगमनतः अस्माकं गृहं पवितं जातं। पवितं जातं, पवित्रम् इति शब्दः न अत्र, पवितं जातं। पवितम् इति रूपं साधु, पवितम् इति रूपमपि साधु। पूतम् इत्यपि प्रयोक्तुं शक्यं। पवितं पूतम् इति द्वयमपि साधु। पूङ् धातोः निष्ठा प्रत्यये अत्र तु क्तप्रत्ययः। पूङः च इति सूत्रेण विकल्पेन इति
अत्रापि इट् अस्ति किन्तु तद् विकल्पेन अस्ति तस्मात् कारणात् इट् अस्ति चेत् पवितः इति रूपम् इडभावे तु पूतम् इति रूपम् तस्मात् कारणात् भवतः आगमनतः अस्माकं गृहं पवितं जातम् इति वा पूतं जातम् इति वा वक्तुं शक्यते किन्तु पुनीतं जातम् इति मातृभाषायां यथा वदामः तत्तु भवितुं नार्हति पुनीतं जातं न भवति पवितं जातम् अथवा पूतं जातम् इति भवितुम् अर्हति अग्रिमं वाक्यम् अद्य बालिका कार्यक्रमे सम्यक् नर्तितवती नृत्यति इति लट्लकारे रूपमस्ति तवतु प्रत्ययः कृतः अस्ति अत्र नर्तितवती नर्तितवती इति अपशब्दः नृत्तवती इति प्रयोक्तव्यम् नृती गात्रविक्षेपे इति धातुः गात्रविक्षेपार्थकः नृती धातुः यद्यपि सेट् तथापि निष्ठा प्रत्यये परे श्वीदितो निष्ठायाम् इति सूत्रेण इटः निषेधः कृतः सेट् धातुः अस्ति अतः नर्तितवती इति वदामि इति चेत् न किमर्थम् इति चेत् तत्र इटः निषेधः केषुचित् प्रसङ्गेषु अतः इटः निषेधः कृतः अस्ति अतः नृत्तः नृत्तवान् इत्येव रूपम् स्त्रीलिङ्गे नृत्तवती इति वक्तव्यम् अतः शुद्धं वाक्यमस्ति अद्य बालिका कार्यक्रमे सम्यक् नृत्तवती इति अग्रिमपृष्ठे नर्तितव्यम् इत्यादिषु इटः श्रवणात् कैश्चित् भ्रान्त्या प्रयुज्येत नर्तितवान् इति अतः सेट् धातुः अस्ति चेदपि सर्वत्र इट् न भवति इदानीं नर्तितव्यं तव्यत् प्रत्यये सति इट् अस्ति तत्र किन्तु क्तप् प्रत्यये सति क्तवत् प्रत्यये सति इट् नास्ति किमर्थमिति चेत् इटः निषिद्धः अस्ति अतः किञ्चित् सूक्ष्मतया अवलोकनीयं कुत्र इट् भवति कुत्र इट् न भवति इति अवलोकनं करणीयं कोशः परिशीलनीयः मध्ये मध्ये ज्ञात्वा प्रयोगः करणीयः अग्रिमसत्रे मिलामः नमो नमः।